श्री हनुमानष्टोत्तर शतनाम स्तोत्र। रामदूतो रामभृत्यो रामचित्तापहारकः राम नाम जपासक्तो रामकीर्ति प्रचारकः रामालिंगन सौख्यज्ञो रामविक्रमहर्षितः रामबाण प्रभावज्ञो रामसेवाधुरन्धरः रामहृतपद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसी रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्यांचितमहामणिः रामायणरसास्वादस्त्रवदश्रुपरिप्लुतः रामकोदण्डटङ्कार सहकारी महाश्वनः रामसायुज्यसाम्राज्य वारोद्घाटनकर्मकृतं रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रेक पुरुषार्थकृतादरः रामायण महाम्भोधि मथनोत्थसुधाघटः रामाख्यकामदुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छेतकरोपलः रामायण महाकाव्य शुक्तिनिक्षिप्तमौक्तिकः रामायण महारण्य विहाररतकेसरी रामपत्नीकपत्नीत्वं सपत्नायितभक्तिमान् रामेङ्कितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षरतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि शमनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमेत्राख्य अव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनाममधुस्यन्द द्वदनाम्बुजशोभितः रामनामप्रभावेण गोस्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्तेकसुलभः ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहृद्गुहः राम रावण संग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजिद्युद्ध लब्धव्रण
लक्ष्मीनारायणैर्गुणाङ्कितः राम ब्रह्मानुसन्धान विधि दीक्षा प्रदायकः राम रावण संग्राम महाध्वर विधान कृत राम नाम महारत्न निक्षेप मणिपेटकः राम ताराधिपज्योत्स्ना पानोन्मत्त चकोरकः रामायणाख्य सौवर्ण पंजर स्थित शारिकः राम वृत्तांत विध्वस्त सीता हृदय शल्यकः राम संदेश वरसाम्बु वहन्नील पयोधरः राम राकाहिमकर ज्योत्स्ना धवल विग्रहः राम सेवा महायज्ञ दीक्षितो राम जीवनः राम प्राणो राम वित्तं रामायत्त कलेवरः राम शोकाशोकवन भञ्जनोद्यत प्रभञ्जनः राम प्रीते वसन्तर्तु सूचकायित कोकिलः राम कार्यार्थोपरोध दूरोत्सारण लंपटः रामायण सरोजस्थ हंसो राम हिते रतः रामानुज क्रोधवहने दग्ध सुग्रीव रक्षकः राम सौहार्द कल्पाद्रु सुमोद्गन मदोहदः रामेषु गति संवेत्ता राम जैत्र रथध्वजः राम ब्रह्म निधिध्यास निरतो राम वल्लभः राम सीताख्य युगल योजको राम मानितः राम सेनाग्रणी राम कीर्ति घोषण डिम्डिमः रामेति द्वक्षराकार कवचावृत्त विग्रहः रामायण महावृक्ष फलासक्त कपीश्वरः राम पादाश्रयान्वेषी विभीषण विचारवित् राम माहात्म्य सर्वस्वं राम सद्गुणगायकः राम जाया विषादाग्नि निर्दग्ध रिपुसैनिकः राम कल्पद्रुमूलस्थो राम जीमूत वैद्युतः रामन्यस्त समस्ताशो राम विश्वास भाजनम राम प्रभावरचित शैत्य वालाग्निशोभितः राम भद्राश्रयोपात्त धीरोदात्त गुणाकरः राम दक्षिण हस्ताब्ज मुकुटोद्भासी मस्तकः राम श्रीवदनोद्भासी स्मितोत्फुल्लकमूर्तिमान् राम ब्रह्मानुभूत्याप्त पूर्णानंद निमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं रामदूतो रामभृत्यो रामचित्तापहारकः रामनाम जपासक्तो रामकीर्ति प्रचारकः रामालिंगन सौख्यज्ञो रामविक्रमहर्षितः रामबाण प्रभावज्ञो रामसेवाधुरन्धरः रामहृतपद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं
रामचंद्र जयाशंसी रामधैर्य प्रवर्धकः राम प्रभाव तत्त्वज्ञो रामपूजन तत्परः राममान्यो रामहृद्यो रामकृत्य परायणः रामसौलभ्य संवेत्ता रामानुग्रह साधकः रामार्पितवचश्चित्त देहवृत्ति प्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्ज षट्पदः रामायण महामाला मध्यांचित महामणिः रामायण रसास्वादस्त्रवदश्रुपरिप्लुतः रामकोदण्डटङ्कार सहकारी महाश्वनः रामसायुज्य साम्राज्य वारोद्घाटन कर्मकृतं रामपादाब्ज निष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रेक पुरुषार्थ कृतादरः रामायण महाम्भोधि मथनोत्थ सुधाघटः रामाख्यकामदुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छेतकरोपलः रामायण महाकाव्य शुक्तिनिक्षिप्तमौक्तिकः रामायण महारण्य विहाररतकेसरी रामपत्नेकपत्नीत्वं सपत्नायित भक्तिमान् रामेङ्कितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षरतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि शमनोद्यतनीरदः रामायण वियद्गङ्गा कल्लोलायित कीर्तिमान् रामप्रपन्नवात्सल्य व्रत तात्पर्य कोविदः रामाख्यान समाश्वस्त सीतामानस संशयः रामसुग्रीवमेत्राख्य अव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधित पराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनाम मधुस्यन्द द्वदनाम्बुजशोभितः रामनाम प्रभावेण गोस्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्तेकसुलभ ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहृद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजिद्युद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः रामरावणसङ्ग्राम महाध्वरविधानकृत रामनाम महारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः रामायणाख्यसौवर्ण पञ्जरस्थितशारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः रामसन्देशवर्षाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः रामसेवा महायज्ञ दीक्षितो रामजीवनः
रामप्राणो रामवित्तं रामायत्त कलेवरः रामशोकाशोकवन भञ्जनोद्यत्प्रभञ्जनः रामप्रीते वसन्तर्तु सूचकायितकोकिलः रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः रामानुजक्रोधवहने दग्धसुग्रीवरक्षकः रामसौहार्दकल्पाद्रु सुमोद्गनमदोहदः रामेषु गतिसंवेत्ता रामजेत्ररथध्वजः रामब्रह्मनिधिध्यास निरतो रामवल्लभः रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिम्डिमः रामेति द्वक्षराकार कवचावृत्तविग्रहः रामायणमहावृक्ष फलासक्तकपीश्वरः रामपादाश्रयान्वेषी विभीषणविचारवित् राममाहात्म्यसर्वस्वं रामसद्गुणगायकः रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचितशैत्यं वालाग्निशोभितः रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासी मस्तकः रामश्रीवदनोद्भासी स्मितोत्फुल्लकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृतपद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसी रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वादस्त्रवदश्रुपरिप्लुतः रामकोदण्डटङ्कार सहकारी महाश्वनः रामसायुज्यसाम्राज्य
वारोद्घाटनकर्मकृतं रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रेक पुरुषार्थकृतादरः रामायण महाम्भोधि मथनोत्थ सुधाघटः रामाख्यकामदुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छेतकरोपलः रामायण महाकाव्य शुक्तिनिक्षिप्तमौक्तिकः रामायण महारण्य विहाररतकेसरी रामपत्नीकपत्नीत्वं सपत्नायित भक्तिमान् रामेङ्कितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षरतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविष्णे सदावाग्नि शमनोद्यतनीरदः रामायण वियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्तं सीतामानससंशयः रामसुग्रीवमेत्राख्य अव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनाम मधुस्यन्द द्वदनाम्बुजशोभितः रामनाम प्रभावेण गोस्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्तेकसुलभः ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहृद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजिद्युद्ध लब्धवृणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः रामरावणसङ्ग्राम महाध्वरविधानकृत रामनाम महारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः रामायणाख्यसौवर्ण पञ्जरस्थितशारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः रामसन्देशवरसाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः रामशोकाशोकवन भञ्जनोद्यत्प्रभञ्जनः रामप्रीते वसन्तर्तु सूचकायितकोकिलः रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः रामानुजक्रोधवहने दग्धसुग्रीवरक्षकः रामसौहार्दकल्पाद्रु सुमोद्गनमदोहदः रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः रामब्रह्मनिधिध्यास निरतो रामवल्लभः रामसीताख्ययुगल
योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषण डिम्डिमः रामेति द्वक्षराकार कवचावृत्तविग्रहः रामायण महावृक्ष फलासक्त कपीश्वरः रामपादाश्रयान्वेषी विभीषण विचारवित् राम माहात्म्य सर्वस्वं राम सद्गुणगायकः राम जाया विषादाग्नि निर्दग्ध रिपुसैनिकः राम कल्पद्रुमूलस्थो राम जीमूत वैद्युतः रामन्यस्त समस्ताशो राम विश्वास भाजनम राम प्रभावरचित शैत्य वालाग्निशोभितः राम भद्राश्रयोपात्त धीरोदात्त गुणाकरः राम दक्षिणहस्ताब्ज मुकुटोद्भासी मस्तकः राम श्रीवदनोद्भासी स्मितोत्फुल्लकमूर्तिमान् राम ब्रह्मानुभूत्याप्त पूर्णानंद निमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं रामदूतो रामभृत्यो रामचित्तापहारकः रामनाम जपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृतपद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसी रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वादस्त्रवदश्रुपरिप्लुतः रामकोदण्डटङ्कार सहकारी महाश्वनः रामसायुज्यसाम्राज्य वारोद्घाटनकर्मकृतं रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रेक पुरुषार्थकृतादरः रामायण महाम्भोधि मथनोत्थसुधाघटः रामाख्यकामदुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छेतकरोपलः रामायण महाकाव्य शुक्तिनिक्षिप्तमौक्तिकः रामायण महारण्य विहाररतकेसरी रामपत्नेकपत्नीत्वं सपत्नायित भक्तिमान्
रामेऽङ्कितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षरतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्य दरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि शमनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्तं सीतामानससंशयः रामसुग्रीवमेत्राख्य अव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनाममधुस्यन्द द्वदनाम्बुजशोभितः रामनामप्रभावेण गोस्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्तेकसुलभः ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहृद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजिद्युद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः रामरावणसङ्ग्राम महाध्वरविधानकृत रामनाममहारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः रामायणाख्यसौवर्ण पञ्जरस्थितशारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः रामसन्देशवरसाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः रामशोकाशोकवन भञ्जनोद्यत्प्रभञ्जनः रामप्रीते वसन्तर्तु सूचकायितकोकिलः रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः रामानुजक्रोधवहने दग्धसुग्रीवरक्षकः रामसौहार्दकल्पाद्रु सुमोद्गनमदोहदः रामेषु गतिसंवेत्ता रामजेत्ररथध्वजः रामब्रह्मनिधिध्यास निरतो रामवल्लभः रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः रामेति द्वक्षराकार कवचावृत्तविग्रहः रामायणमहावृक्ष फलासक्तकपीश्वरः रामपादाश्रयान्वेषी विभीषणविचारवित् राममाहात्म्यसर्वस्वं रामसद्गुणगायकः रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्राणपरायणः
प्रभावरचितशैत्यं वालाग्निशोभितः रामभद्राश्रयोपात्तं धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासी मस्तकः रामश्रीवदनोद्भासी स्मितोत्फुल्लकमूर्तिमान् रामब्रह्मानुभूत्याप्तं पूर्णानन्दनिमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं रामदूतो रामभृत्यो रामचित्तापहारकः रामनाम जपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृतपद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसी रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वादस्त्रवदश्रुपरिप्लुतः रामकोदण्डटङ्कार सहकारी महाश्वनः रामसायुज्यसाम्राज्यद् वारोद्घाटनकर्मकृतं रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रेक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्थसुधाघटः रामाख्यकामदुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छेतकरोपलः रामायणमहाकाव्य शुक्तिनिक्षिप्तमौक्तिकः रामायणमहारण्य विहाररतकेसरी रामपत्नेकपत्नीत्वं सपत्नायितभक्तिमान् रामेङ्कितरहस्यज्ञो राममन्त्रप्रयोगवितं रामविक्रमवर्षरतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि शमनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्तं सीतामानससंशयः रामसुग्रीवमेत्राख्य
अव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधित पराक्रमः रामार्ति ध्वंसनचण चूडामणिलसत्करः राम नाम मधुस्यन्द द्वदनाम्बुजशोभितः राम नाम प्रभावेण गोस्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्तेकसुलभः ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहृद्गुहः राम रावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजिद्युद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः राम रावणसङ्ग्राम महाध्वरविधानकृत राम नाम महारत्न निक्षेपमणिपेटकः राम ताराधिपज्योत्स्ना पानोन्मत्तचकोरकः रामायणाख्यसौवर्ण पञ्जरस्थितशारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः रामसन्देशवरसाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः रामशोकाशोकवन भञ्जनोद्यत्प्रभञ्जनः रामप्रीतिवसन्तर्तु सूचकायितकोकिलः रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः रामानुजक्रोधवहनी दग्धसुग्रीवरक्षकः रामसौहार्दकल्पद्रु सुमोद्गनमदोहदः रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः रामब्रह्मनिधिध्यास निरतो रामवल्लभः रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिम्डिमः रामेति द्वक्षराकार कवचावृत्तविग्रहः रामायणमहावृक्ष फलासक्तकपीश्वरः रामपादाश्रयान्वेषी विभीषणविचारवित् राममाहात्म्यसर्वस्वं रामसद्गुणगायकः रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचितशैत्यं वालाग्निशोभितः रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासी मस्तकः रामश्रीवदनोद्भासी स्मितोत्फुल्लकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन
कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकम्।